उद्यद्भानुसहस्रभास्वरपरव्योमास्पदम् निर्मलज्ञानानन्दघनस्वरूपममल ज्ञानादिभिः षड्गुणैः जुष्टं सूरिजनाधिपं रुद्धृतरथाङ्गाब्जादिभूषोज्ज्वलं श्रीभूसेव्यमनन्तभोगिनिलयं श्रीवासुदेवं भजे। आमोदे भुवने प्रमोद उत सम्मोदे च सङ्कर्षणं प्रद्युम्नं च दधा निरुद्धमपि तान् संहार सृष्टिस्थितिः कुर्वाणान्मतिमुख्यषड्गुणवरैः युक्तां स्त्रियुग्मात्मकैः व्यूहाधिष्ठितवासुदेवमपि तं क्षीराब्धिनाथं भजे। वेदान्वेषणमन्दराद्रिभरण क्ष्मोद्धारण प्रसृतप्रह्लादावन भूमिभिक्षण जगद्विक्रान्तयो यत्क्रियाः दुष्टक्षत्रनिबर्हणं दशमुखाद्युन्मूलनं कर्षणं कालिन्द्या अतिपापकं सनिधनं यत्क्रीडितं तन्नुमः। यो देवादिचतुर्विधेषु जनिषु ब्रह्माण्डकोशान्तरे संभक्तेषु चराचरेषु च विशन् आस्ते सदान्तर्बहिः विष्णुस्तं निखिलेष्वनुष्वनुतरं भूयस्सु भूयस्तरं स्वाङ्गुष्ठप्रमितं च योगिहृदयेषु आसीनमीशं भजे। श्रीरङ्गस्थलवेङ्कटाद्रिकरिगिर्यादौ सतेष्टोत्तरे स्थाने ग्रामनिकेतनेषु च सदा सान्निध्यमासेदुषे अर्चारूपिणमर्चकाभिमतितः स्वीकुर्वते विग्रहं पूजां चाखिलवाञ्छितान् वितरते श्रीशाय तस्मै नमः। प्रातर्विष्णोः परत्वादिपञ्चकस्तुतिमुत्तमां पठन् प्राप्नोति भगवत् भक्तिं वरदनिर्मिताम्।